किरातवाराही स्तोत्रम्। अस्य श्रीकिरातवाराही स्तोत्रमहामन्त्रस्य दुर्वासो भगवान् ऋषिः अनुष्टुप् छन्दः। श्रीकिरातवाराही मन्त्रारूपिणी देवता हुं बीजं रं शक्तिं क्लीं कीलकं मम सर्वशत्रुक्षयार्थं श्रीकिरातवाराही स्तोत्रजपे विनियोगः। उग्ररूपा महादेवीं शत्रुनाशनतत्परां क्रूरां किरातवाराहीं वन्देऽहं कार्यसिद्धये। स्वापहीनां मदालस्यां प्रमत्तां तामसीं द्रष्टां करालवदनां विकृतास्यां महावराम् ऊर्ध्वकेशीमुग्रतरां सोमसूर्याग्रिलोचनां लोचनाग्रिस्फुलिङ्गाद्यैर्भस्मीकृत्वा जगत्त्रयं मोदयन्ती मट्टहासैर्मुहुर्मुहुः खड्गं च मुसलं चैव पाशं शोणितपात्रकं ददतीं पञ्चशाकैः स्वैः स्वर्णाभरणभूषितां गुञ्जमालां शङ्खमालां नानारत्नविभूषितां वैरीपत्रिकण्ठसूत्रे क्षेदन चुररूपिणीं क्रोधोदत्तां प्रजाहन्तु चुरिकेव स्थितां सदा जितरम्बोरुयुगलां रिपुसंहारताण्डवीं रुद्रशक्तिं परां व्यक्तमीश्वरीं परदेवतां विभज्य कण्ठद्रष्टाभ्यां पिबन्तीमसृजं रिपोः गोकण्ठमिव शार्दूलो गजकण्ठं यथा हरिः कपोतायश्च वाराही पतत्यशनया रिपो सर्वशत्रुं च शुष्यन्ति कम्पन्ति सर्वव्याधयः विधिविष्णुशिवेन्द्राद्या मृत्युभीतिपरायणः एवं जगत्त्रयक्षोभकारक क्रोधसंयुतां साधकानां पुरःस्थित्वा प्रवदन्तीं मुहुर्मुहुः प्रचरन्तीं भक्षयामि तपः साधकते रिपून् ते पेयानो ब्रह्मजिह्ना शत्रुमारणतत्परां त्वगसङ्गां समेदोस्थितमञ्जा शुक्लानि सर्वदा भक्षयन्ती भक्तशत्रोरचिरात् प्राणहारिणीम् एवं विधा महादेवीं याचेऽहं शत्रुपीडनं शत्रुनाशनरूपाणि कर्माणि कुरु पञ्चमी सर्वशत्रुविनाशार्थं त्वमाहं शरणं गतः तस्मादवश्यं शत्रूणां वाराहि कुरु नाशनं पातुमिच्छामि वाराहि देवी त्वं रिपुकर्मतः मारयाशु महादेवी तत्कथां तेन कर्मणा आपदः शत्रुभूताय गृहेत राजकाञ्चयाः नानाविधाश्च वाराहि स्तम्भयाशु निरन्तरं शत्रुग्रामगृहान् देशान् नाष्ट्यान्यपि च सर्वदा उच्चाटयाशु वाराहि वृकवत् प्रमताशु तान् अमुकामुकसञ्जाश्च शत्रूणां च परस्परम् विद्वेषय महादेवी कुर्वन्तं मे प्रयोजनं यथा नश्यन्ति रिपवस्तथा विद्वेषणं कुरु यस्मिन् काले रिपुस्तभ्यं भक्षणाय समर्पितम् इदानीमेव वाराहि भुक्ष्वेदं कालमृत्युवत् मां दृष्टा ये जना नित्यं विद्वेषन्ति हसन्ति च दूषयन्ति च निन्दन्ति वराह्येतान् प्रमारय हन्तु ते मुसलः शत्रून् अशनेः पतनादिव शत्रुदेहान् हलं तीक्ष्णं करोतु शकलीकृतां हन्तु गात्राणि शत्रूणां द्रष्टां वाराहि ते शुभे सिंहद्रष्टैः पादनैर्कैः हत्वा शत्रून् सुदुस्सहान् पादैर्निर्पीड्य गात्राणि महिषो यथा तां स्थाडयन्ति शृङ्गाभ्यां रिपुं नाशय मेधुना विमुक्तैर्बहुवीरार्वाक्यैरचिरात् शत्रुनाशनं कुरु वश्यं कुरु वाराहि भक्तवत्सले एतत्किरातवाराह्यं स्तोत्रमापन्निवारणं मारकं सर्वशत्रूणां सर्वाभीष्टफलप्रदं त्रिसन्ध्यं पठते यस्तु स्तोत्रेक्तु फलं मश्रुते मुसलेनाथ शत्रूंश्च मारयन्ति स्मरन्ति ये ताच्यारूढां सुवर्णाभां चपेत्तेषां न संशयः अचिराद्युस्तरं साध्यं हस्तेनाकृष्य दीयते एवं ध्यायेञ्च पेदेवीमाकर्षणफलं लभेत् अश्वारूढां रक्तवर्णां रक्तवस्त्राद्यलङ्कृताम् एवं ध्यायेञ्च पेदेवीं जानवश्यमाप्नुयात् द्रष्टां धृतभुजां नित्यं प्राणवायुं प्रयच्छति दुर्वास्यां संस्मरे देवीं भूलाभं याति बुद्धिमान् सकलेष्टार्थदा देवी साधकस्तत्र दुर्लभः इति श्रीकिरातवाराही स्तोत्रम्।